देवस्वः प्रथमानागुं सुरक्षणगुं शतरुद्रमं शतं पिबो पवसनपा शत सीता नवान शत सीता मत उत्तर सात तुङ्गा दङ्गा करं देवा देवः इन्द्रोदभतः पिष्टा स तमयार विषयार सनयादीत यत्र शिलो हरस विकप्रियदामानि यत्र सरस्वमेघस्य विकप्रियदामानि यत्र दशविकवश विकप्रियदामानि यत्र प्रियदामानि यत्र सोमस्य प्रियदामानि यत्र इन्द्रस्य प्रियदामानि यत्र सवितु प्रियदामानि यत्र वंश प्रियदामानि यत्र वनस्पते प्रियप्रथ श्री यत्र देवानां प्रियधामानि यत्र अग्निहोत्र प्रियधामानि तत्रैव प्रस्तुते उपस्तुते उप वा या न्यायास इव कृति करन्ति वो देव वनस्पति हविर्जता हो हविर्जता हविर्होत जज हरिजन्य कल्पन्तं प्राणजन्य कल्पन्तं चक्षुजन्य कल्पन्तं श्रोत्रजन्य कल्पन्तं वाग्जन्य कल्पन्तं मनोजन्य कल्पन्ताम् आत्माजन्य कल्पन्तं ब्रह्मजन्य कल्पन्तं ज्योतिर्जन्य कल्पन्तं गुं स्वरजन्य कल्पन्तं कृष्णजन्य कल्पन्तं कल्पन्तं जन्यजन्य कल्पन्तं सोमसरीच दीक्षसामसदेव अगन्नामिता अभूम पद पद प्रदा अभूम अभूम स्वाहा। हरि ओं स्वस्तिरेन्द्रो वृद्धस्रवः स्वस्ति न पोखा विश्वे वेदः स्वस्तिरतारक्षो अरिष्टनेमि स्वस्तिर्बृहस्पति ददातु। ॐ पय पृथिवं पयोखादि कुपादिबन्धसपादा पय स्वाति विष्णुरदातमसि विष्णुतेषु विष्णु सर्वसि विष्णु ध्रुवसि वैशामसि विष्णवे त्वा। ॐ अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वासव देवता रुद्र देवता दित्य देवता वासु देवता विश्वे देवा देवता बृहस्पति देवता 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 द्वादश।